ससेत राम लक्ष्मण भ्याम नमः। फिर तुलसी। राम तुलसी पत्र ओम ससेत राम लक्ष्मण भ्याम नमः। ईराम ओम ससेत राम लक्ष्मण भ्याम नमः। जल। एतानि गंधपुष्प धूप तांबूल यथाभाव नानाविधि नैवेद्यानि ओम ससित राम लक्ष्मण भ्याम नमः। जलिराम आत्मनिराम ओम ससित राम लक्ष्मण भ्याम नमः। माँ के जल नीचा फूल हाथ जोड़ो। ओम एक पुष्पांजलि ओम ससित राम लक्ष्मण भ्याम नमः। प्रणाम करके चढ़ाओ। ऐसा भगवान का पायकोड़ी बाचर बक चढ़ा दो। ये सब भगवान का। लिए फूल लिए कौन फूल वाली है पंडित जी? लड़का फूल सब कम करने का कम है ना। हाँ वो सब ले लिया। लड़का को नहीं नहीं एक डेढ़ में लेते ना। हाँ एक टाको को नहीं जो तो लिया। हाथ जोड़ो हाथ जोड़ो। ओम ध्यायत सत्यम गुणातीतम गुणत्रिय सन्निवितम लोकनाथम त्रिलोकेशम त्रिलोकेशम पीताम्बरधरम हरिमम इंदिवर दलश्यामम शंकरचक्रम गदाधरम गोकुला नंदनम जगतम ब्रूमम इदम ज्ञानपुष्पम ओम भगवते श्री सत्यनारायण। कटोरी में मंदा यंगाय सर्व पाप भगवते श्री सत्यनारायण। इदम गंगाजलम समानितम आचमनीयम प्रतिग्रहताम इदम आचमनीयम ओम भगवते श्री सत्यनारायणाय नमः। एतानि अद्यानि आत्मनीयम स्नानीयम पुनरात्मनीयम ओम सत्यनारायणाय नमः। ओम गंगे च यमुने च गोदावरी सरस्वती नर्मदे सिंधु कावेरी जले समाहितम स्नानात् प्रतिग्रहताम इदम स्नानीयम ओम भगवते श्री सत्यनारायणाय नमः। एहिमे कनि गंगा जल मिला दियौ, तुलसी दियौ ओहिमे। गंगा जल नहि मिला दियौ। गंगा जल आयल है? हाँ दे ओहिमे मिला दियौ गंगा जल। अर्घा लऽ कऽ दियौ ने, ओना ओना कने छै। कने कऽ कऽ तुलसी जे छै। नहि भऽ गेलै कि ज्यादा नहि मिलबऽ के भऽ गेलै। लिअ दुनू हाथ पकड़ि लिअ। स्नान करबाउ। ओम अनाथ नाथ सर्वज्ञ गृहवान परिपूजित स्नानम पंचामृत देव गृह्यान प्रोक्त इदम पंचामृत स्नानीय ओम भगवते श्री सत्यनारायणाय नमः। हाँ सबटा आराम आराम से बीचे में ढारब जल दियौ राखो एक कात जल। इदम शुद्ध स्नानीय ओम भगवते श्री सत्यनारायणाय नमः। কোন চ্যানেল লাইক করো কি করবি মাঝে মাঝে কোন চ্যানেল লাইক করো কি? यूट्यूब। यूट्यूब पर। पर कनि जल छीट दियौ। कथी नाम है चैनल के? आरजे मिथिला। व्हाट्सएप पे वो अथी पर छोड़े एक लोग। स्वास्तिना इंद्र वृत्रवा स्वास्तिना पूषा विश्वेदा स्वास्तिना रथास्व स्वास्तिना बृहस्पति बृहस्पति देवतां ओम भगवते श्री सत्यनारायणाय नमः। अगरबत्ती सबके हल्दी से नहीं लागा अगरबत्ती। ऊपर कर जल जल। ये हमारे भाई के ना अगुबाजी। ओम दामोदर नमस्ते तु त्राहि मां भवसागर ब्रह्मा सूत्रम श्रोत्रियम गृहान पुरुषोत्तम इदम यज्ञोपवीतम। एगो भेज देलियै, ओहि पर लाइव देखियौ, ओहि पर लाइव चला रहल यऽ गोपाल भाई पूरा सही से। व्हाट्सएप पर भेज देलियै। कहि दियौ। वाक्य तेल ढारै छी। वएह तऽ अहूँके व्यूअर देखब। तेल ढारै छी, प्रसाद में। की कहल? चंदन लिअ। ओम श्रीखंड चंदनम दिव्यम गंगाडियम सुमनोहरम विलेपनम सुर श्रेष्ठ चंदनम प्रतिगृहताम इदम श्रीखंड चंदनम ओम भगवते श्री सत्यनारायणाय नमः। बटिया नहीं का फिर चंदन लिया। इदम श्रीखंड चंदनम ओम भगवते श्री सत्यनारायणाय नमः। फिर चंदन। इदम श्रीखंड चंदनम ओम भगवते श्री सत्यनारायणाय नमः। ये सब खाना पापड़ जो ले ऊपर से अच्छा अच्छा वाला तोड़बे नहीं केलक सब। जति लिए ना फूल नहीं जति लिए। ओम ज्योतिदा सुर श्रेष्ठा कंबुजा सुशोभना वासुदेव जगन्नाथ पृथ्वर्ते प्रतिग्रहताम एते ज्योतिदा ओम भगवते श्री सत्यनारायणाय नमः। बटजाम खिलाओ। फिर ज्योति लिया। एते ज्योतिदा ओम भगवते श्री सत्यनारायणाय नमः। फिर ज्योति लिया। एते ज्योतिदा ओम भगवते श्री सत्यनारायणाय नमः। फूल लिया। ओम सुगंधिनी सुपुष्पाणि केशकालो तद्रवाणि स्वमया एतानि पुष्पाणि ओम भगवते श्री सत्यनारायणाय नमः। बटिया में फिर फूल ले। एतानि पुष्पाणि ओम भगवते श्री सत्यनारायणाय नमः। फिर फूल लिया। एतानि पुष्पाणि ओम भगवते श्री सत्यनारायणाय नमः। ओम नाना पुष्पा विचित्रा ढोलियां पुष्प माल्यं सुशोभितां एतानि पुष्प माल्यानि ओम भगवते श्री सत्यनारायणाय नमः। ओम तुलसी हेमरूपां च रत्नरूपां च मञ्जरीं भौमोच वरदां तुभ्यं पर्यामि हरिप्रियां एतानि तुलसी पत्राणि ओम भगवते श्री सत्यनारायणाय नमः। एतानि तुलसी पत्राणि ओम भगवते श्री सत्यनारायणाय नमः। एतानि तुलसी पत्राणि ओम भगवते श्री सत्यनारायणाय नमः। एतानि दुर्वादलानि ओम भगवते श्री सत्यनारायणाय नमः। कबन बुआ प्रसाद सब उम्हर हेतन ओहि समय तुलसी गिरा देथिन। तुलसी लग जा सब जगह गिरा सब प्रसाद में।